ಎಲ್ಲರಿಗೂ ನಂತರ ಸ್ವಲ್ಪ ಥಂಡಿ ಶೀತ ಆಗಿತ್ತು ಅದರಿಂದ ಕ್ಲಾಸನ್ನು ಬಿಡೋಕ್ಕಾಗಲಿಲ್ಲ ಇವತ್ತಿಂದ ಮತ್ತೆ ಹೇಳ್ತಾ ಇದ್ದೀನಿ ಅದರಲ್ಲಿ ಭಕ್ತಾಮರ ಸ್ತೋತ್ರ ಶ್ರೀ ಆದಿನಾಥ ಯನಮಃ ಶ್ರೀ ಮಾನತುಂಗಾಚಾರ್ಯ ವಿರಚಿತ ಭಕ್ತಾಮರ ಸ್ತೋತ್ರ ಮೂವತ್ತಾರನೇ ಶ್ಲೋಕ ಹೇಳಬೇಕು उन्निद्र हेम नवपङ्कजपुञ्जकान्ति पर्युल्लसन्नकमयूङ्कशिकाभिरामौ पादौ पदानि तव यत्र जिनेन्द्र दत्त पद्मानि तत्र विबुधाः परिकल्पयन्ति उन्निद्र हेम नवपङ्कज पुञ्जकान्ति पर्युल्लसन्नख मयूङ्क शिखाभिरामौ पादौ पदानि तव यत्र जिनेन्द्रदत्तः पद्मानि तत्र विबुधाः परिकल्पयन्ति उन्निद्र हेम नवपङ्कज पुञ्जकान्ती पर्युल्ल सन्नक मयूङ्क शिखाभिरामौ पादौ पदानि तव यत्र जिनेन्द्रदत्तः पद्मानि तत्र विबुधाः परिकल्पयन्ति उन्निद्र हेम नवपङ्कज पुञ्जकान्ति पर्युल्ल सन्नक मयूख शिखाभिरामौ पादौ पदानि तव यत्र जिनेन्द्रदत्तः पद्मानि तत्र विबुधाः परिकल्पयन्ति उन्निग्रहे मनवपङ्कजपुञ्जकान्ति पर्युल्लसन्नकमयुङ्कशिकाभिरामौ पादौ पदानि तव यत्र जिनेन्द्रद पद्मानि तत्र विबुधा परिकल्पयन्ति पुन्निग्रहे मनवपङ्कजपुञ्जकान्ति पर्युल्लसन्नकमयूकशिकाभिरामौ पादौ पदानि तव यत्र पद्मानि तत्र विबुधा परिकल्पयन् निद्रहे मनवपङ्कजपुञ्जकान्ति पर्युल्लसन्नमयूकशिकाभिरामौ पादौ पदानि तव यत्र दिनेन्द्र दत पद्मानि तत्र विबुधा परिकल्पयन्ति इद मूवत्योर्न यथा तव विभूति प्रभुज्जिनेन्द्र धर्मोपदेशनविधौ न तथा परस्य यादृक् प्रभा दिनकृतः प्रहताण्डकारा तादृक्कुतो ग्रहगणस्य विकासिनोऽपि इत्थं यथा तव विभूति प्रभुज्जिनेन्द्रा धर्मोपदेशना विधौ न तथा परस्य यादृक्प्रभा दिनकृतः प्रहतान्धकारा तादृक्कुतो ग्रहगणस्य विकासिनोऽपि वित्तं यथा तव विभूतिरभुज्जिनेन्द्रा धर्मोपदेशनविधौ न तथा परस्य यादृक्प्रभा दिनकृतः प्रहतान्धकारा तादृक्कृतो ग्रहगणस्य विकासिनोऽपि इत्तं यथा तव विभूतिरभोजिनेन्द्रं धर्मोपदेशनविधौ न तथा परस्य यादृक् तादृक्कुतो ग्रहगणस्य विकासिनोऽपि वित्तं यथा तव अभिभूतिरभोजिनेन्द्रा धर्मोपदेशनविधौ न परस्य यादृक्प्रभादिनकृतः प्रहतान्धकारा तादृक्कुतो ग्रहगणस्य विकासिनोऽपि इत्थं यथा तव विभूतिरभुजिनेन्द्रा धर्मोपदेशनविधौ न तथा परस्य या दृक्प्रभादिनकृतः प्रहतान्धकारा तादृक्कुतो ग्रहगणस्य विकासिनोऽपि जबलो चिन्वाणी माता की जय